दिशन्तु मे देव सदा त्वदीया दया तरंगानुचरा कटाक्षाः श्रोत्रेषु पुंसाम् अमृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुं। श्री गुरुभ्यो नमः। वंदे संस्कृत मातरम्। नमांसि शुभ सायं। वयम् अस्मिन् किञ्चित् अस्तु किञ्चित् पूर्वं किं प्रवृत्तम् इति दृष्ट्वा अग्रे गच्छामः। मालविकायाः वाक्यानि। सापि महाराजे अनुरागवती अस्ति। तत्र धारिण्याः आदेशानुगुणं तत्र प्रमदवनम् आगतवती। प्रमदवनम् आगत्य स्वस्याः विरहावस्थां स्वगतं साय तत्र वर्णयति। अनन्तरं बकुलावलिकायाः प्रतीक्षायां सा तत्रैव अशोकवृक्षस्य समीपे सा उपविष्टा अस्ति। तावत्पर्यन्तं एतद् कृतवन्तः। इदानीं विदूषकः मालविकां पश्यति। प्रमदवनं विशालम् अस्ति। एकत्र विदूषकः महाराजः, अन्यत्र अशोकवृक्षः, तत्र अन्यत्र अस्ति। तस्य समीपे मालविका बकुलावलिका एवम् अस्ति। अतः समानकाले तद्वयम् उभयोः दृश्यं द्रष्टुं शक्नुमः, वाक्यानि अपि श्रोतुं शक्नुमः रङ्गमञ्चे। विदूषकः वदति, सः हसति, हि हि इत्यति सः अतीव सन्तुष्टः। इयं सीदुपानोद्वेजितस्य मत्स्यण्डिकोपनता इति। अत्र एव अहं वक्तु कामा आसम्। दिस् हियर् इस् द फैन् शुगर् फार् वन् हू इस् ओवर् इण्टाक्सिकेटेड् वित् लिकर् इति अस्ति तस्य आङ्ग्लवाक्यं। तत्र थियरी द्वयम् अस्ति, इत्युक्ते अर्थद्वयम् इति वक्तुं शक्नुमः। एकं तु मत्स्यखण्ड इत्यपि अस्ति, मत्स्यण्डिका उपनता, मत्स्यखण्डिका उपनता इति पाठान्तरे अस्ति। मत्स्यखण्डः प्रायः यः मद्यपानं पिबति, मद्यपानेन उद्विग्नः अस्ति, मदोन्मत्तः अस्ति, तस्य तेन सह मद्यपानेन सह खादितुं मत्स्यस्य खाद्यं लैक् फ्रैड् फिश् तथा इति एकः अर्थः। किन्तु अन्यः अर्थः अस्ति शर्करा इति, शर्करा शुगर्। मत्स्यण्डिका नाम दट् इस् काल्ड् इट्स् शर्करा विशेषः, बिकास् द शुगर् ग्रान्युल्स् दे रिसेम्बल् द एग्स् आफ् फिश्। इट् इस् स्लैट्लि येलोइश् वैट् इन् कलर्। मत्स्यण्डसदृशं द्रष्टुम् इति अस्ति। सो दिस् इण्ट्रेस्टेड् मी टु फैण्ड् औट् किमर्थं तस्य पदस्य उपयोगः अत्र विदूषकः करोति इति। तत्र जीर्णामृतमञ्जरि इति वैद्यकीय एतत् पुस्तकं, तत्र उक्तमस्ति, मदयति नहि मद्यं जातु चेत् पीतमद्यं, पिबति घृतसमेतां शर्करामेव सद्यः इति। इत्युक्ते एन्शियण्ट् मेडिकल् वर्क्स् प्रिस्क्रैब् द यूस् आफ् शुगर् एस् एन् आण्टिडोट् अगेन्स्ट् ओवर् इण्टाक्सिकेशन् इन् दर् सेक्षन् डिवोटेड् टु मदात्यय चिकित्सा। अत्र केचन न तत्र कोऽपि विशेषः नास्ति इति अपि केचन विद्वांसः वदन्ति, किन्तु मम मनसि कालिदासः केवलं तादृशं सामान्य एतत् तत्रापि उद्वेजितस्य, सः हि हेज़् आल्रेडि ड्रङ्क्, हि इस् इण्टाक्सिकेटेड्,
प्रायः आरम्भे एव तद् आवश्यकं भवति अण्ड अत्र अन्यः एकः एकः विषयः अवगतः कथम् एतस्य एंटीडोट वत् कार्यं करोति इति रास्पुटिन द 20th सेंचुरी रशियन मिस्टिक एंड पॉलिटिकल एडवाइजर सो ही वाज पॉइजन्ड सम पीस स्वीट पेस्ट्रीज वर गिवन व्हिच वर लेस्ड विद साइनाइड सो ही सर्वाइव्ड द ईटिंग एंड वन थियरी सेज ये रसायन शास्त्रं पठितवन्तः केमिस्ट्री प्रायः तेषां एतत् उपयोगाय अपि भवति and even to explore and even to find out whether this is a true or just a myth or some hearsay or something just something he has Kalidasa has told or whether it is true please find out and let me know so kim vadati this Rasputin he survived that eating of that pastry so one theory says the carbonyl groups in the sugar molecules created an immediate antidote by reacting with the cyanide to form cyanohydrins the cyanohydrins that I read it as they have different see these chemical reactions how they form all this it's an amazing thing in India itself atah mama manasi prayah idanim sah आसवपानेन उद्भ्रान्तः तस्य केवलम् आसवं न पीतवान् सः विरहस्य उत्कण्ठा स्थितौ अस्ति तस्य इदानीं यथा ज्वरः अपगच्छति तथा ज्वरः कदा अपगच्छति ज्वरस्य ज्वरः इत्युक्ते तापः तस्य यदा शमनं भवति तदा स्वस्थ इति वक्तुं शक्नुमः तथा अत्र महाराजस्य उन्मत्तः आसीत् सः विरहावस्थायाम् इदानीं विदूषकस्य वचनं किं वदति इत्युक्ते भवतः उन्मत्तदशायाः किं पूर्ववत् तद् नास्ति इति दट् कम्स् डौन् दट् फीवर् आर् दट् इन्टाक्सिकेशन् लुक् एट् दट् विच् इस् अ वेरि विच् ब्रिङ्ग्स् डौन् युवर् इन्टाक्सिकेशन् तथा वदति अतः अत्र मम तु मम अभिप्राये अत्र प्रायः शर्कराम् उद्दिश्य एव उक्तवान् इति मत्स्यण्डिका इति उपनता इत्युक्ते तस्यैव कृपया ये तद्विषये अधिकं जानन्ति यदि वक्तुम् इच्छन्ति वक्तुं शक्नुवन्ति अन्म्यूट् कृत्वा अनन्तरम् अग्रिमकक्षायाम् अथवा मेल् द्वारा अपि सूचयतु अहम् अत्र अन्येभ्यः अन्यैः सह तस्य विषयविनिमयं करोमि अस्तु राजा महाराजस्य विदूषकस्य वाक्य महाराजः विदूषकस्य वाक्यं न अवगच्छति यतः तस्य मनः तु वसन्त सौन्दर्यवीक्षणे वसन्त लक्ष्म्याः सौन्दर्यवीक्षणे आसीत् यद्यपि सः खिन्नः तथापि सः इदानीं तत्र वृक्ष बहुविध पुष्पाणि आसन् तत्सर्वं दृष्ट्वा अतीव सन्तुष्टः आसीत् तस्य मनः पुष्पवत् विकसितम् आसीत् एतन्मध्ये सः एवं वदति अतः अयि किम् एतत् इति पृच्छति तदा विदूषकः साक्षात् किम् इति वदति एषा खलु नातिपर्याप्तवेषोत्सुकवर्णैः वर्णैव एकाकिनी मालविका अदूरे तिष्ठति कदाचित् गत कक्षायां कापि भगिनी वा महोदयः पृष्टवान् कुत्रचित् किं भवति अवग्रहचिह्नं विना अपि तद् चिह्नस्य किमर्थम् आवश्यकता अस्ति इत्युक्ते तत्र अकारः अस्ति इति तत् सूचयितुं तद् तं विना अपि तस्य अर्थः स एव भवति अतः तद्विषये चिन्ता मास्तु विदूषकः वदति एषा खलु एषा इत्युक्ते सा मालविका अत्र अस्ति खलु नातिपर्याप्तवेषा नातिपर्याप्तवेषा इत्युक्ते
इदानीं तस्याः स्थितिः अपि तत्सर्वम् एवम् अस्माभिः एतत्सर्वम् ऊहां कर्तुं शक्यते. नाति पर्याप्तवेश अत्यन्त विभूषणैः आभूषणैः सा न अलङ्कृता. केवलं यत् अत्यन्तसरल भूषणानि एव धृतवती सामान्यवेषेण. उत्सुका उत्सुकवर्ण उत्सुकवर्ण इत्युक्ते तस्याः मुखे तादृशी कान्तिः नास्ति, किञ्चित् म्लानवदना अस्ति. एकाकिनी सा तत्र एका एव उपविशति खलु बकुलावलिकायाः प्रतीक्षायाम्. एकाकिनी मालविका अदूरे तिष्ठति, सा दूरे नास्ति. अदूरे इत्युक्ते दूरस्य विरुद्धपदम्. समीपे एव तिष्ठति, तिष्ठति इत्युक्ते अत्रैव स्थिता अस्ति, अत्रैव अस्ति इति. साक्षात् सा तिष्ठति इति न, अत्रैव समीपे वर्तते. सहर्षं कथं मालविका सः अतीव अत्यन्त आश्चर्यचकितः. किं स्वप्नः वा मालविका अत्र कथं वा आगच्छति? तस्याः तु निराशा एव जाता आसीत्. पुनः कदापि मालविका मालविकायाः दर्शनं न भवेत् इति. अतः अत्यन्त आश्चर्यचकितः अत्यन्त सन्तोषेण पृच्छति कथं मालविका अथ किम् इत्युक्ते अथ किम् इत्युक्ते हि इस् क्वैट् श्योर् देन् वाट् इति. शक्यम् इदानीं जीवितम् अवलम्बितुम्. इदानीं पूर्वम् उक्तवान् किमपि प्रतिदिनस्य व्यापारे मनः नास्ति, कुत्रापि मनः नास्ति, कुत्र गच्छामि, किं करोमि इति विलापं कृतवान् खलु. इदानीं वदति अब्बा शक्यम् इदानीं जीवितम् अवलम्बितम्. इदानीं किञ्चित् मम जीवनस्य आशा जीवितुम् आशा आगता. त्वदुपलभ्य समीपगतां प्रियां हृदयमुच्छ्वसितं मम विक्लवं तरुवृतां पथिकस्य जलार्थिनः सरितमारसितादिव सारसात्. एतत् द्रुतविलम्बितं वृत्तं. तस्य मध्ये शीघ्रं भवति, अनन्तरं पुनः विलम्बः, तथा पदानां तथा भवति. त्वदुपलभ्य समीपगतां प्रियां हृदयमुच्छ्वसितं मम विक्लवं तरुवृतां पथिकस्य जलार्थिनः सरितमारसितादिव सारसात्. तात्पर्येण एतस्य श्लोकस्य अर्थः लैक् एन् ओएसिस् इन् द डेसर्ट् तावदेव. किन्तु अत्रापि कालिदासस्य किञ्चित् पक्षीणां स्वभावः, कथं पक्षिणां शब्देन कलकल शब्देन एव तत्र जलम् अस्ति इति ज्ञायते. तादृशं ज्ञानमपि वयं द्रष्टुं शक्नुमः. इट् इस् नाट् मेण्डेटरी दट् एव्रिवेर् वि आर् ट्रैङ्ग् टु फैण्ड् औट् हौ कालिदास ब्रिङ्ग्स् औट् दिस्. वि नीड् नाट् गो इन् टु द मैक्रोस्कोपिक् डीटेल्स्, बट् येट् टु एन्जाय् वि केन् जस्ट् अड्मैर् हिस् अब्सर्वेशन् जस्ट् बै अब्सर्विङ्ग् the sound made by the birds that somewhere close by in the close vicinity there is a source of water. Sarvatra rasasya kim nishpidya nishpidya by forcibly we need not bring out any information. If prasangika rupena tad bhavati tad aswadya gachhamah. Astu atra anvayam vadami. आरसितात् अन्ते अस्ति खलु, चतुर्थपादे अस्ति, सरितम् आरसितात् इति अस्ति अत्र. आरसितात् तकारेण आरसितात् सारसात् द्वितीयपदम्. तरुवृतां सरितम् तरुवृतां सरितम् उपलभ्य जलार्थिनः पथिकस्य विक्लवं हृदयं इव
समीपगतां प्रियां उपलभ्य पुनः उपलभ्य यू कैन एक्चुअली गिव टू नंबर्स दोज हु आर नोटिंग डाउन इफ यू आर नंबरिंग देम एज आई एम रीडिंग उपलभ्य यू कैन गिव फाइव एज वेल एज 14 सो दीज वर्ड्स कैन बी टेकन ट्वाइस इवन अदरवाइज इट कैन बी अध्याहार यू कैन जस्ट पुट इट इन द ब्रैकेट्स एंड देन टेक जस्ट फॉर द कन्वीनियंस ऑफ मीनिंग उपलभ्य मम विक्लवम अगेन विक्लवम सी विक्लवम नंबर इज 8 एंड 16 विक्लवम पुनः हृदयम उच्छ्वसितम हृदयम उच्छ्वसितम तावदेव तत्र स्थगयामि पुनरेकवारं पठामि आरसितात् सारसात् तरुवृताम् उपलभ्य जलार्थिनः पथिकस्य विक्लवम् हृदयम् इव पुनः त्वत् समीपगतां प्रियां उपलभ्य मम विक्लवम् उच्छ्वसितम् मम विक्लवम् हृदयम् उच्छ्वसितम् अस्तु अर्थं पश्यामः आंग्ल अनुवादं पठामि आंग्ल अनुवादं न पठामि तस्य कः आशयः इति वदामि अत्र किं भवति विदूषकस्य वचनैः वचनेन महाराजस्य मनसि इदानीं मालविकायाः दर्शन पुनर्दर्शन विषये पुनः आशा उत्पन्ना अस्ति तत् कथम् अस्ति इति सः वदति द होप विद विच द किंग हैज बीन इंस्पायर्ड ही कंपेयर्स टू द सिमिलर फीलिंग ऑफ रिलीफ एक्सपीरियंस्ड बाय अ ट्रैवलर पार्च्ड विद थर्स्ट व्हेन ही सडनली हियर्स waterfalls it can be waterfall or this sort of crane the birds waterfalls cry and knows that a river must be in the vicinity so the sarasas are the aquatic birds mostly in north india sarasi bhavaha sarasaha iti so hearing from you tvat upalabhya this is the literal translation त्वत् उपलभ्य विदूषकम् उद्दिश्य वदति सः फ्रम् यू ऐ हेविंग कम टू नो दैट मालविका इज इन द क्लोज विसिनिटी हियरिंग फ्रम यू दैट माय बिलवेड इज नियर माय डिस्ट्रेस्ड हार्ट फील्स रिलीव्ड लाइक द हार्ट ऑफ अ ट्रैवलर लॉन्गिंग फॉर वाटर वेर ही लर्न्स फ्रॉम द क्राई ऑफ द सारसा बर्ड्स दैट अ ट्री कवर्ड रिवर इज हियर अस्तु इदानीं संस्कृतपदानि पश्यामः आरसितात् आरसितम् इत्युक्ते पक्षिणः शब्दं कुर्वन्ति खलु तत् आरसितात् इत्युक्ते पक्षिणां कलकल शब्देन आरसितात् सारसात् आरसितात् सारसात् शब्दितात् सारसा पक्षिणः किम् अभवत् तरुवृतां सरितं तरुवृतां तरवः पादपाः तरुभिः वृक्षैः सः प्रदेशः वृक्षैः आवृतः अस्ति मध्ये जलम् अस्ति सरितम् इत्युक्ते जलम् उपलभ्य यथा तद् उपलभ्य इति प्राप्य जलार्थिनः पथिकस्य हृदयम् इव जलार्थिनः पथिकस्य विक्लवं हृदयम् इव जलार्थी एकः पथिकः अतीव श्रान्तः अस्ति प्रायः घर्मेण पीडितः अस्ति जलम् अन्विष्य सः गच्छन् अस्ति तादृशः जलार्थिनः पथिकस्य विक्लवं विक्लवम् इत्युक्ते इट् हेज़् टू मीनिङ्ग्स् वन् इस् विक्लव इस् अतीव दुःखितः अथवा तृषितः इति अत्र महाराजस्य पक्षे he has been very very
like a helpless condition owing to his despair, that whether he might see her in future or not. Viklavam hridayam uchvasitam, like it tasya uchvasitam idam etadapi arthadvayam vadati. Ekam tu asha sah santushtah jalam prapya pathikah जलम न प्राप्नोति समीपे अस्ति इति सः जानाति. कथं जानाति? आरसितात् सारसात् शब्द सारस पक्षिणः ते शब्दं कुर्वन्ति. तेन शब्देन जलार्थी पतिकः किं चिन्तयति? समीपे एव तरुवृतां सरितं प्राप्नोमि इति तस्य मनसि आशाभावना उत्पन्ना भवति. तथा त्वद् उपलभ्य त्वया त्वद् उपलभ्य भवतः सकाशात् माल समीपगतां प्रियां ज्ञात्वा मम प्रिया अत्रैव समीपे अस्ति इति वार्तां ज्ञात्वा मम विक्लवं हृदयमपि उच्छ्वसितम्. तस्य स्वस्य हृदयस्य दशां सारस पक्षिणः शब्दात् पान्थस्य यथा संतोषः भवति, जलं यः अतीव तृषार्थः सः जलविषये ज्ञात्वा यथा संतुष्टः भवति, तथा मम प्रिया समीपे एव अस्ति इति ज्ञात्वा अहमपि संतुष्टः अस्मि. अथ क्व तत्र भवति? अत्र पदानां तथा क्लेशः नास्ति. अनन्तरं महाराजस्य वाक्यानि सर्वाणि पद्यरूपे एव सन्ति. तत्र कारणं सः अतीव संस्कारवान् महाराजः, अतः अतीव वर्णनं वसन्तवर्णने अपि संस्कृतकाव्येषु किं भवति, नाटकं वा भवतु, इदानीं पञ्चतन्त्रे अपि सर्वं चम्पू इति न वदामः. एतादृशं चम्पूकाव्यस्य अन्य किञ्चित् लक्षणानि अपि भवन्ति. अत्र किं भवति इत्युक्ते नाटके वा भवतु अथवा पञ्चतन्त्र हितोपदेशादि ग्रन्थेषु किं भवति, यत्र सारभूतं किमपि वक्तव्यं भवति तत् पद्यरूपेण एव भवति. तत्र कारणम् अल्पैः पदैः अतीव विस्तारं यद् वक्तुम् इच्छति तत् संक्षेपेण पद्यरूपेण वक्तुं शक्यते. अतः पद्यस्य स एव स्वारस्यं. महाराजस्य सर्वाणि वर्णनानि तत् सर्वं पद्यरूपेण एव अतः अस्ति. अत्र अग्रे गच्छामः. सः वदति विदूषकः, एषा ननु तरुराजि मध्यान् निष्क्रान्ता इत एव आगच्छति. एषा मालविका तरुराजि मध्यात् निष्क्रान्ता, सा समीपे आगच्छन्ति, तत्र एकत्र स्थिता प्रायः. तरुराजि इस् लैक् रो आफ् ट्रीस्. तरुराजि मध्यात् निष्क्रान्ता, शी इस् एमर्जिङ्ग् फ्रम् द रो आफ् ट्रीस् निष्क्रान्ता इत एव आगच्छति. प्रायः सा, एतदपि शक्यते, सा इतोपि तत्र न उपविष्टा, तत्र अशोकवृक्षस्य समीपे उपविशामि विश्रब्धम् इति उक्तवती. वेर् ऐ एम् नाट् नोटिस्ड् बै एनीबडि, ऐ विल् जस्ट् सिट् अण्ड् फर् सम् टैम् अन्डिस्टर्ब्ड्, तथा वदति खलु. अतः सा आगच्छन्ती अस्ति, इतोपि न उपविष्टा. तादृशीं विदूषकः प्रथमं पश्यति, अनन्तरं महाराजमपि दर्शयति. अतः एषा ननु तरुराजि मध्यात् निष्क्रान्ता इत एव आगच्छति. वयस्य पश्याम्येनां महाराजस्य एतत् पद्यं तु सः कामातुरः, एवम् एतत् उक्तिः एव अस्ति, कामातुराणां न भयं न लज्जा इति. अतः सः मालविकायाः सौन्दर्यवर्णनं करोति. प्रायः स्त्रीणां सौन्दर्यवर्णनं सर्वत्र, सौन्दर्यलक्षणानि कानि कानि इति सर्वत्र बहु, इदानीं सौन्दर्यलहर्यामपि भगवत्पादैः शङ्कराचार्यैः मातुः सौन्दर्यवर्णनमस्ति. तत्र स्त्रीणां सौन्दर्यम् इत्युक्ते यद्यत् तद् शास्त्रमेव अस्ति,
किं लक्षण किमपि एतद् एकं शास्त्रमस्ति यत्र कथं एकैकम् अङ्गमपि कथं भवितव्यम् इति अस्ति। सामान्यतया स्त्रीणां सर्वत्र पश्यामः, किन्तु रामायणे सुन्दरकाण्डे सीता पृच्छति तत्र रामस्य पुरुषस्य देहलक्षणं सामुद्रिकलक्षणम् इति हस्तसामुद्रिकन तत्र सीता पृच्छति अस्तु भवान् रामस्य दूतः इति आत्मानं आत्मनः परिचयं कृतवान्, यदि तथा यदि तत् सत्यम् अस्ति तर्हि श्रीरामस्य एकैकस्य अङ्गस्य एतत् विवरणं ददातु, कथमस्ति श्रीरामः इति सा पृच्छति। तत्र सुन्दरकाण्डे हनुमान् तस्य हस्तः कथमस्ति सम्पूर्णं महा श्रीरामस्य वर्णनं करोति तत्र तत्र प्रायः तत्र एकमात्रम् अहं पठितवती, अन्यत्र सामान्यतया स्त्रीणामेव अङ्गाङ्गस्य लक्षणानि सौन्दर्यलक्षणानि। अस्य अत्र महाराजः मालविकायाः सौन्दर्यवर्णनं करोति। एतद् आवश्यकं वा? एतत् सर्वं भवति मध्ये मध्ये तादृश एतत् किञ्चित् एतादृशपद्यानि अपि अतीव विरलानि तथा न बहूनि न सन्ति। विपुलं नितम्बबिम्बे मध्ये क्षामं समुन्नतं कुचयोः अत्यायतं नयनयोः मम जीवितमेतद् आयाति। मम जीवितमेतद् एषा कथमस्ति इत्युक्ते मम जीवितम् एव आगच्छति इव। She is like as if she is the my life is coming, the hope of my life or my life is coming iti atra kim tasya vishala nitambe madhyatanuho simha kati iti purvampi tasyaha malavikayaha deha saundaryam vayam kasmin प्रायः तस्याः नाट्यस्पर्धासमये दृष्टवन्तः। मध्ये क्षामं तस्याः कटिः क्षीणा अस्ति, समुन्नतं तुङ्गस्तना सा, अत्यायतं नयनयोः अतीव विशालनेत्रे ईदृशी मालविका। मम जीवितम् एतद् आयाति यथा मम जीवितम् एव आगच्छति इव। ता मालविका आगच्छन्ती अस्ति, तं पश्यामि चेत् मम जीवितमेव तस्य हृदयं तत्रैव गतम्। इदानीं अग्निमित्रस्य हृदयं मनः सर्वं तस्य समीपे नास्ति एव। मालविकां प्रति तद् सः प्रेषितवान् हृदयम्। अतः यदा मालविका तत्र आगच्छन्ती अस्ति सः चिन्तयति ओहो मम हृदयं सर्व आगच्छन् अस्ति, मम जीवनस्य आशा आगच्छन्ती अस्ति इति वदति। सखे पूर्वस्मादवस्थादन्तरम् आरूढा तत्र भवति। सः मालविकां दृष्ट्वा यद्यपि तस्याः मुखं म्लानम् अस्ति पूर्वस्मादवस्थात्, पूर्वं कदा दृष्टवान् महाराजः? नाट्यस्पर्धायामेव प्रथमवारं दृष्टवान्, तदा यथा तां दृष्टवती पूर्वस्मादवस्थान्तरम् आरूढा तत्र भवति। सा इतोपि शी इस् मोर् चार्मिङ्ग्। पूर्वं when I saw her, compared to that she is more charming iti tasya manasi tatha asti, yadyapi sa tasyaha mukhe hasaha nasti ativa bhushanani nasanti tathapi idanim tam pashyami chet purvam sundari eva asit kintu idanim itopi adhikatara drishyate। तथा हि पुनः यदा यदा सः वर्णनं कर्तुम् इच्छति तत्र एकं पद्यम् आगच्छति। शरकाण्ड पाण्डुगण्डस्थलेयमाभाति परिमिताभरण माधव परिणतपत्र कतिपय कुसुमेव कुन्दलता। अत्रापि पुनः उपमां विना कालिदासः कथं वा सः नाटकं वा काव्यं रचयति? उपमा कालिदासस्य, उपमा इत्युक्ते कालिदासस्य एव, हि हेस् द अथारिटी।
शरकांड पांडु गंडस्थले गंडस्थलेयम् आभाति परिमित आभरण माधव परिणत पत्र कतिपय कुसुम इव कुंदलता एतद् अन्वयं वदामि शरकांड पांडु गंडस्थल परिमिताभरण इयम् माधव परिणत पत्र कतिपय कुसुम कुंदलता इव आभाति सुलभमस्ति शरकांड पांडु गंडस्थल परिमिताभरण पदद्वयमपि मालविकायाः विशेषणे शरकांड पांडु गंडस्थल परिमिताभरण इयम् मालविका कथम आभाति कथम दृश्यते माधव परिणत पत्र कतिपय कुसुम कुंदलता इव इदानीं परिमिताभरण तस्याः आभरणानि आंग्ल अनुवादं पश्यामि with her broad cheeks pale like the stalk of a reed stalk of a reed astu vadami tasyartam and wearing but a few ornaments she appears like a kunda kunda pushpam ityukte kannada bhashayam suji malligeti tasya mallikayaha ekaha visheshaha kunda pushpam mallika eva like a kunda creeper having its leaves ripened by the spring and it only few flowers once punah patami with her broad cheeks pale like the stalk of a reed that's the main thing here pale like the stalk of a reed and wearing but a few ornaments she appears like a kunda creeper mainly comparison is between malavika and the creeper maybe she has become thinner to what he had seen her earlier kunda creeper having its leaves ripened by the spring and with only few flowers atra sharakanda ityukte sahayaka trina vishesha like one variety of grass kanda that's the stalk usually if you see a blade of grass the stalk will be light green the blade of grass will be green but the stalk usually any even the flower stalk that will be white so pandu is that yellowish white color so she has been virahavasthayam sa this a pale yellow color usually the people who are anemic usually the doctors tell that they are she is not interested maybe that is also a reason so, tasyaha bhojane asaktihi nasti alankarane asaktihi nasti atah sah katham asti iti kalidasah tasyaha varnanam karoti sometimes we feel that it is too much but kavya even idanintana chalachitreshu api कामपि यत्र प्रीतिः प्रेम प्रणय एतत् सर्वम् आगच्छति एकैकं सूक्ष्मांशमपि तत्रापि विवाहात् पूर्वम् एतत् सर्वं विशेषमेव भवति यदि सः नेत्रे उन्मीलयति निमीलयति सर्वं सुन्दरमेव भवति तदेव भक्ताः किं कुर्वन्ति भगवतः विषये तादृशम् अनुभवम् आधरं मधुरं वदनं मधुरं इति कृष्णस्य तथा अस्ति अथवा इयलि कृष्ण कर्णामृते अपि अस्ति अथवा तमिल प्रबन्धेषु अपि अस्ति आळ्वार अनुभवः एवमेव भक्ताः भगवन्तं नायिका भावनया एव दृष्ट्वा स्तोत्रेषु तेषाम् अनुभवं कथयन्ति अत्र लौकिककाव्येषु एकः प्रियकरः भवति एकः प्रेयसी भवति प्रियकरस्य प्रेयस्याः सर्वं सुन्दरं दृश्यते तस्याः अपि प्रियकरस्य सर्वं सुन्दरं दृश्यते अतः अत्र मुखं म्लानमुखं वा भवतु अथवा सा कृशा वा भवतु स्थूला वा भवतु सर्वत्र सौन्दर्यमेव दृश्यते
शरकांड पांडु गंडस्थल गंडस्थल तत्र प्रायः पूर्वं तद्दिने स्पर्धायां स इतोपि किञ्चित् पुष्ट अथवा किञ्चित् आरोग्ययुत दृष्ट किन्तु इदानीं कथम् अस्ति किञ्चित् कृशा जाता इव शरकांड पांडु गंडस्थल हर चीक्स आर पेल दे आर लुकिंग वेरी पेल एंड परिमिताभरण विथ वेरी वेरी मिनिमल आर्नमेंट्स कथम आभाति तस्य उपमा अत्र अस्ति माधव परिणत पत्र माधव इत्युक्ते वसंत माधव वसंत मासे परिणत पत्र तत्र कारण द्वयम् अस्ति वन इज इन स्प्रिंग यूजुअली द लीव स्टार्ट द न्यू फोलिएज स्टार्ट्स आर इट कैन बी लाइक द लीव्स व्हिच हैव अपीयर्ड ऑलरेडी दे यूजुअली दे फॉल not so easily but here atra tasyah malavikayah tulana kutra krita asti atra bahuni parnani na santi latayam katipaya kusuma kusumani api idam idanim kusuma kusumani arabdhani tadrshi kundalataiva kunda mallika lataiva asti prayah krisha drishyate kinchit वर्णे अपि किञ्चित् म्लान मुख पाण्डुवर्ण दृश्यते अस्तु अग्रे गच्छामः एषापि भवानिव मदनव्याधिना परिमृष्टा भविष्यति ए विदूषकस्य कार्यं किम् एतस्य एषः विरहाग्नौ पतितः सः किम् इन्धनं पूरयति सः एषा अपि यदा यदा महाराजः एवं वदति मालविकायाः सौन्दर्यं पूर्वस्मात् इतो किञ्चित् न्यूना न्यूनं जातम् इति तस्य कारणं वदति एषा अपि एषा मालविका अपि भवान् इव यथा भवान् कामपीडितः तथैव एषा अपि मदनव्याधिना प्रेम रोगी एष मदन रोगेण परिमृष्टा भविष्यति एषा अपि पीडिता परिमृष्टा इत्युक्ते क्लिष्टा पीडिता भविष्यति अतः अत्र महाराजः एव एक एवं वदति सौहार्दम् एवं पश्यति सौहार्दम् सुहृद्भावः सौहार्दम् इत्युक्ते इदानीं विदूषकस्य मनसि किम् अस्ति तस्य प्रिय सखः महाराजः अतः यत्र स्नेहः अस्ति मनसि सर्वदा तेषां मनः यथा अस्ति तथैव चिन्तयति सो सः किं वदति भवतः सुहृद्भावः मम विषये एवं समानदृष्टिं ददाति इट् इस् जस्ट् युवर् the very intimate friendship that makes you speak like this atra anya anyam swarasyam asti maharajasya samanya samanyata kevalam maharajasya etina yada dvau prema jale patitau priyakarasya manasi api sa preyasi mayi mayi pritiyuta va iti shanka asti tasyah api manasi ओ प्रियकरः माम् इच्छति वा मयि अनुरक्तः वा इति शङ्का अस्ति अन्येषां सर्वेषाम् एतत् अतीव स्पष्टं भवति वयं प्रेक्षकाः जानीमः एतत् चलच्चित्रमेव उदाहरणं वदामि तत्र सः पृच्छति स्वमित्रं सा मयि अनुरक्ता वा इति संशय दृष्ट्या पृच्छति पुनः सा नायिका अपि सखीं पृच्छति सः नायकः मयि अनुरक्तः वा न वा न जानीति वयं तु जानीमः सर्वे जानीमः तत्र अन्यपात्राणि सर्वे जानन्ति केवलं तयोः एतद् एतादृश तत् प्रायः पुनः पुनः पौनःपुन्येन दृढीकर्तुं तथा कुर्वन्ति इति मन्ये अतः राजा वदति न न तस्याः मनसि किमपि तथा न स्यात् भवतः सौहार्दं भवान् मम विषये अतीव स्नेहवान् अस्ति अतः एवं वदति इति महाराजः
वदति। अनन्तरं पुनः अस्माकं दृश्यं मालविका, दट स्पॉटलाइट इज फोकस्ड ऑन मालविका अगेन। अयं स ललित दोहदापेक्ष गृहीत कुसुम नेपथ्य उत्कंठिता माम अनुकरोति अशोक अनुकरोति अशोक तावदस्य प्रच्छाय शीतले शिलापट्टे निषण्णा भूत्वा आत्मानं विनोदयामि। पदानि पश्यन्तु, कालिदासस्य अतीव कोमल पदानि। एतादृश काव्यानां नाटकानां संस्कृत काव्यानां पठनेन किं भवति, संस्कृत भाषायाः समृद्ध एतत् किं वदामः, द अबंडेंस ऑफ वर्ड्स एंड एकैक कवेः एकैका शैली भवति। पदानां कथं वैदर्भी शैली, गौड़ी एवं मागधी, भिन्न भिन्न शैलीनां परिचयः। अनन्तरं अनेक एकैकस्य पदस्य अनेक पर्याय पदानां परिचयः भवति। एंड देन दीस वाचो उक्तयः, देयर वेर लाइक इडियम्स, कथम एतेषां, एतत् सर्वं वयं संस्कृत अध्येतॄणां महान् उपयोगाय भवति। अस्तु, अयं सः, अयम् इत्युक्ते मालविका अशोकम् उद्दिश्य वदति, अयं सः ललित दोहदापेक्ष्य, ललित दोहद, ललित अतीव जेंटल, जेंटल किक, इट इज नॉट, शी इज नॉट गोइंग टू किक द ट्री with the decorated foot, she will just lightly, gently stroke. Lalita dohada apekshya, Lalita dohada apekshya grihita kusuma nepatya. Kusuma nepatya, nepatya is that vesha. So how is this Ashoka? He is craving or longing for that dohada to adore himself with that kusumani, grihita kusumane patya, to dress himself with those flowers or just to blossom. Utkantitam mam anukaroti ashokaha. How is this ashoka tree? Punaha tasyaha manasi ashokam pashyati, sa chintayati, ho yeshaha api माम इव अस्ति, कथम तस्य दोहदस्य अपेक्षा, किमर्थम कुसुमानि धर, कुसुमानि पल्लवितुम अथवा कुसुमानि धर्तुम। उत्कंठः, उत्कंठा हैज हियर हिज उत्कंठा इन वृक्षस्य पक्षे, इट्स एंशियसली वेटिंग फॉर माय जेंटल किक। मम मनसि अपि अशोक इव माम अनुकरोति इव, I am craving for the king's to meet the king and late like the, I have to marry him and further it goes on. Both of us are in the same, we are sailing in the same boat. Tatha mam anukaroti, it's imitating me. Tavat asya prachhaya shitale, tasya vrikshaha vishalaha asti, tasya chhayaya, prachhaya, prakrishta chhaya, a very dense chhaya, ativa gadha asti, prachhaya ataha, chhaya tatha asti iti karanataha, tatra shitala vayuhu, tatra dharmaha nasti, ataha tatra shilapatte, a stone slab, shilaphalake, nishanna bhutva, upavishya, आत्मानं विनोदयामि। अत्र विनोदयामि इत्युक्ते मम मनः अन्यत्र, विल जस्ट डाइवर्ट माय सेल्फ इति विनोदयामि। विदूषकः तत्र विदूषकस्य वचनं शृणुमः चेत् मालविका अतीव समीपे अस्ति वा इति भाति, किन्तु तथा नास्ति। सा अतीव सूक्ष्म श्रवण शक्ति शक्तिमान विदूषकः, अतः एषा उत्कंठितां माम अनुकरोति अशोकः इति वदति खलु। अतः विदूषकः, श्रुतं भवता उत्कंठितास्मि इति अत्र भवत्या मन्त्रितं,
he's just waiting for some opportunity or chance to prove that Malavika is equally interested in the king, and he wants to prove to his friend that whatever I said is not false. Ataha tadrudi kartum savadati shrutam bhavata utkantitasmi iti atra bhavatya mantritam sa idam idanim uktavati khalu utkantita iti tat padam shrutavan va idanim bhavata vishwasa asti va mama va vachane ityukte sa api tvai anurakta iti. पुनः राजा तस्य सः इतोपि अधिकं दृढीकरणम् इच्छति नैतावता भवन्तं प्रसन्नतर्कं मन्ये हे तत्र एवं सा उत्कंठिता इति एकं पदम् उक्तवती केवलं तेन अहं सापि मयि अनुरक्ता इति प्रसन्नतर्कं तथा इट्स पूर्वम् उक्तवान् खलु सौहार्द एवम् एतद् इट् इस् जस्ट् यु आर् मेन् आफ् अन्एरिङ्ग् कञ्जेक्चर् संथिङ्ग् लैक् दट् कुतः तदस्य कारणं वदति इत्युक्ते न प्रसन्नतर्कं मन्ये इति भवन्तं ये अत्र इफ् ऐ रीड् दट् इन् आर्डर् नैतावता इति अस्ति खलु एतावता भवन्तं प्रसन्नतर्कं न मन्ये जस्ट् बै दिस् जस्ट् बै कमिङ्ग् टु कन्क्लूशन् दट् सा उत्कण्ठिता इति उक्तवती दट् डजन्ट् मीन् वाट् एवर् यु आर् टेलिङ्ग् इस् ट्रू कुतः वोढा कुरबकरजसां किसलय पुटभेदसीकरानुगतः अनिमित्तोत्कण्ठामपि जनयति मनसो मलयवातः वोढा कुरबकरजसां किसलय पुटभेदसीकरानुगतः अनिमित्तोत्कण्ठामपि जनयति मनसो मलयवातः कुरबकरजसाम् अन्वयक्रमं वदामि कुरबकरजसां वोढा किसलय पुटभेद तदेकपदमेव किसलय पुटभेद सीकरानुगतः मलयवातः मनसो मनसो इत्युक्ते मनसः अनिमित्त अनिमित्त उत्कण्ठाम् अपि अनिमित्त उत्कण्ठाम् अपि जनयति कुरबकरजसां वोढा किसलय पुटभेद सीकरानुगतः मलयवातः मनसः अनिमित्तोत्कण्ठाम् अपि जनयति सो हि इस् टेलिङ्ग् वोढा इत्युक्ते वाहकः वहति इति मलयवातः तत् तस्य वायोः स्वभावः अनन्तरम् एषः कीदृशः कीदृशः मलयमारुतः चूत पल्लवैः तत् सुगन्धं सुरभितः मलयवातः अथवा चन्दन स्पर्शेन सुरभितः मलयवातः अथवा भिन्नभिन्नवृक्षाणां सुगन्धैः पूरितः मलयवातः अतः वोढा इस् द केरियर् वहति वाहकः अन्यः अर्थः अस्ति a person who is married ityapi asti parineta ityapi asti vidushaka is anxious to prove to the king that Malavika is also equally or she is also pining away with love for him so he points out at her word utkantita and the king declines to accept this interpretation as utkanta can be caused by various causes एषः तु वसन्तमासः सो द किङ्ग् डिक्लैन्स् टु अक्सेप्ट् दट् अक्सेप्ट् दिस् इण्टर्प्रिटेशन् एस् उत्कण्ठा केन् बि कास्ड् बै वेरियस् कासस् द विण्ड् फ्रम् द मलया मौण्टेन् बेरिङ्ग् अलाङ्ग् द पोलन् आफ् कुरबका फ्लवर्स् एण्ड् अकम्पनीड् वित् ड्राप्स् आफ् वाटर् इश्यूयिङ्ग्
from the opening folds of tender leaves produces longing in the mind even without a definite cause. सह किं वदति महाराजः पश्यतु मित्रा पश्य भवान् किं वदति केवलं उत्कंठा इति पदम एकं स्वीकृत्य मालविका मयि अनुरक्ता इति वदति उत्कंठितायाः कारणानि बहूनि सन्ति एषः तु मल वसंत मासः सर्वत्र वातावरणे सर्वत्र यत्र कुत्रापि पश्यामः सौंदर्यमस्ति पुष्पाणि विविध वर्ण पुष्पाणि सन्ति वृक्षः अपि गाढ पत्रैः गाढः अस्ति सर्व पक्षिणः वृक्षेषु उपविश्य कोकिलः सारस पक्षिणः विभिन्न भिन्न पक्षिणः तत्र कूजन्ति अतः तत्र सौंदर्यस्य कारणं यथा एवम् अस्ति सर्वेषां मनसि एतादृश सर्वे एतादृश परिसरेण प्रभाविताः भवन्ति इति सः वदति कुरवक पुष्पाणां परागस्य वाहकः कुरवक रजः रजस् इत्युक्ते तस्य परागः द पोलन दट द विंड इज कैरिंग कुरवक रजसां ओढा इत्युक्ते कुरवक पुष्पाणां परागस्य वाहकः अनेन अस्य अत्र एतेन पदेन कुरवक रजसां वोढा इति सुगंधः सुगंधभरितः वायुः इति तत्र ध्वनितः किसल एंड अनन वन मोर थिंग इज किसलय पुटभेद सीकरानुगतः सीकर शीकर द्वावपि सन्ति द्वावपि स्तः पदे सीकर इज द ड्रॉप्स ऑफ वाटर किसलय पुट भेद सीकर अनुगतः किसलय इज द स्प्राउट व्हेन द ट्रीज आर द लीव्स आर अगेन ऑल ओल्ड लीव्स द ट्रीज रिन्यू देयर फोलियेज अगेन न्यू लीव्स आर कमिंग एंड इट्स फोल्डेड नॉट इट ओपन द लीव्स आर इट्स लाइक किसलय पुट पुट यूजुअली इट्स नॉट फुल्ली ओपन एंड इट हैज द ड्यू ड्रॉप्स किसलय पुट भेद सीकर अनुगतः दट मीन्स ऑल दीज माइन्यूट ऑब्जर्वेशंस व्हेन यू सी ऑन अ फाइन मॉर्निंग द ड्यू ड्रॉप्स इवन ऑन द ब्लेड ऑफ ग्रास वी सी दे आर लाइक पर्ल्स सो फुल्ली विद नेचर एट इट्स बेस्ट सो इट्स एंजॉयड हियर एतादृश मलयवातः अनिमित्त उत्कंठामपि अनिमित्त इत्युक्ते किम् अत्र निमित्तमेव नास्ति कारणमेव नास्ति तादृशानां मनसः अपि उत्कंठां जनयति यस्य मनसि किमपि भावना अपि नास्ति एतादृश सुंदर परिसरे रसिकस्यापि मनसि रसिकता इत्युक्ते सौंदर्यास्वादने तस्यापि दृष्टिः अथवा मनः तत्र लग्नं भवति अत्र केवलं तस्य आशयः एवमेव केवलं प्रियविरहितान् एषः मासः उत्कंठितान् न करोति वसन्तमासस्य सौन्दर्यमेव एवमस्ति यत् कारणं विना सर्वान् अपि सर्वेषां मनसि उत्कंठा इत्युक्ते स्टार्ट अप एक्साइटमेंट विदाउट एनी रीजन एषः जनयति मालविका इदानीम् उपविष्टा वयस्य इतस्तावदावां लतांतरितौ भवावः सः वदति गौतमं यो राम महाराजानं नन महाराजः एव विदूषकं वदति वयस्य मित्र इतस्तावत् अत्र आगच्छ आवां लतांतरितौ भवावः अत्रैव लेट अस कंसील आर हाइड अवरसेल्व्स लता तत्र गुल्म द श्रब्स आर देयर लतांतरितौ इत्युक्ते हाइडिंग बिहाइंड द श्रब्स भवावः दृष्टि गोचरं यथा न भवावः तथा अत्रैव वृक्षस्य पृष्ठतः तिष्ठावः तदा विदूषकः
दूरे इरावतीं पश्यति. इरावती अग्निमित्रस्य द्वितीय राज्ञी. इरावतीमिव दूरे समर्थयामि सः पश्यति ताम् तस्याः आकृतिं दृष्ट्वा सा इरावती इव दृश्यते. अतः सः इरावतीम् इव दूरे समर्थयामि. He is not yet sure, but still he is just he is getting a glimpse of her. सा तत्रैव आगच्छन्ती अस्ति. प्रायः तया सह अन्या तस्याः चेटी बहु निपुणिका अस्ति. अतः तां दृष्ट्वा अनन्तरं तस्य मनसि एतदपि अस्ति, यदि इरावती आवाम् अत्र पश्यति तत् कार्य किमपि विघ्नम् उत्पादयति, अतः किञ्चित् जागरूको भव इति महाराजम् उद्दिश्य वदति. महाराजः किं करोति, न हि कमलिनीं दृष्ट्वा ग्राहम् अवेक्ष्यते मतङ्गजः. कमलिनी अत्र कमलिनी इत्युक्ते इवन् अ पाण्ड् इस् काल्ड् एस् अ कमलिनी. अत्र सः तस्य आशयः एवं कमलं कमलपुष्पं कोऽपि इच्छति. कः इच्छति, मतङ्गजः द एलिफेण्ट्. It takes that this thing. It wants to eat that what is that kamalasya, that stalk. It's a favorite of elephants. So kamalinim drishtva graham avekshate, nahi graham avekshate. Graha is a crocodile, alligator. Nahi kamalinim drishtva graham avekshate matangajaha. Atra kimapi navadati raja. स्व इरावती इति नाम नास्ति, किमपि नास्ति. जस्ट् थ्रू दिस् सेण्टेन्स् इट् इस् टोल्ड् दट् डस् एन् एलिफेण्ट् हू इस् सो फाण्ड् आफ् द लोटस् प्लाण्ट् हेसिटेट् टु गो नियर् इट् फर् द फियर् आफ् दट् आलिगेटर् दट् मैट् बी इन् द पाण्ड्. इत्युक्ते अहं तु मालविकाम् इच्छामि, मालविका समीपं गन्तुम् इच्छामि, अतः इरावती वा भवतु धारिणी वा भवतु अहं न गणयामि इति अतीव धैर्येण वदति. अनन्तरं किं भवति इति पश्यामः. विलोकयन् स्थितः, मालविकाम् एव पश्यन् सः स्थितवान् अस्ति. अण्ड् दिस् मतङ्गज वर्ड् फर् एलिफेण्ट् somewhere I have read matanga maharsheh jata hai thi tasya adhika vivaranam na janami kimartham matanga jaiti gajasya drishtva vadami. Astu malavika punaha hridaya nishphalan manorathan manorathat nishphalat manorathat virama sa स्वस्यै वदति. हृदय स्वस्याः हृदयम् उद्दिश्य निष्फलात् मनोरथात्. निष्फल इत्युक्ते तत्र फलं भवति वा न वा न जाने, किमर्थम् एतादृश मनोरथः भवत्याः, एतस्मात् अलम् इति. किं माम् आयासयसि, किमर्थं मां पुनः पुनः महाराजस्य विषये चिन्तनं, यथा महाराजस्य विषये एव मनः पुनः पुनः प्रवर्तते, एतेन मम आयासः भवति. हे हृदय अलं भवतः, एतस्मात् अलम् इति हृदयमुद्दिश्य वदति. प्रश्नान् पश्यामः, किमपि न चेत् अत्र भगिनी वा अमिरित् इति अस्ति, सा वदति बाल्ये लैक् शी इस् टेलिङ्ग् वियर् रिमार्क् अबौट् शुगर् लिमिटिङ्ग् द इण्टाक्सिकेशन् रिमैण्डेड् अ कान्वर्सेशन् वित् मै मदर् इन् चैल्ड्हुड् लेट् एट् नैट् द स्वीट् सेलर् वुड् शौट् औट् पेडास् फर् सेल् He asked her, why should anyone want to buy pedas so late at night? She told us that sweets apparently
the intoxicating effects of wine is limited with sugar. तदेव आई फील तत्र कारणं विना सः तथा न लिखति इति ममापि किमपि कारणं स्यात् अस्तु इफ यू नो एनी अदर डीटेल्स यू कैन डेफिनेटली शेयर इट विथ मी अस्तु वा यतः अत्र समयः अपि समाप्तः अनन्तरं एवमेव एतत् इट्स नॉट जस्ट वन वे ट्रैफिक अहम् यत् किमपि वदामि तदेव अंतिम एतत् एवम् इट्स नॉट द अल्टीमेट और फाइनल अतः परस्पर विचार विनिमयेन वयम् अधिकं ज्ञातुं शक्नुमः यदि एतद्विषये अधिकं जानन्ति उन्मत्तस्य शर्करायाः प्रयोजनं किमर्थं क्रियते कुत्र कृतम् अस्ति इदानीमपि क्रियते वा तस्य कारणं किम् एतादृश विवरणानि सन्ति चेत् महान् सन्तोषः वयमपि तद्विषये इतोपि ज्ञात्वा अस्तु तावदेव प्रश्नाः न सन्ति अतः तद् ज्ञात्वा अग्रे गच्छामः तथैव ज्ञानस्य वदामः खलु आचार्यात् पादम् आदत्ते पादं शिष्यः स्वमेधया पादं स ब्रह्मचारिभ्यः अत्र किं भवति परस्परविचारविनिमयेन उभयोः ज्ञानं वर्धते अनन्तरं कालक्रमेण तु आजीवनं मरणपर्यन्तम् अस्माकं ज्ञानवर्धनं भवत्येव अतः तथा न चिन्तयतु यत्किमपि विशेष अंशः अस्ति अथवा मध्ये अहं न उक्तवती तद्विषये भवन्तः जानन्ति चेत् कृपया सूचयन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 धन्यवादाः शुभरात्रि